हिदाश्च सुराश्च समाहिताश्च कुलेशजाताश्च महागुणेषु मनस्विनः वृतां वरिष्ठः कोट्ये ग्रदस्ते सपृदाश्च योधा तदेकदेशेन बलस्य दावत् केचित्तवादेशकृतोऽपि यान्तु तौ राजपुत्रौ विनगृह्य मूढौ परेषु ते भावयितुं प्रभावं निशाचराणामधिपो नुजस्य विभीषणस्योद्यमव्याख्यमिष्टं जग्राह बुद्ध्या सुरलोकशत्रु महाबलो स राजमुख्यः क्रोधं स जातं हृदये निरुध्ये विभीषणोक्तं वचनं सुपूज्य उवाच रक्षोऽधिपतिर्महात्मा विभीषणं शस्त्रभृतां वरिष्ठम् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रीकायां संहितायां सुन्दरकाण्डे दूतवदननिवारणं नाम द्वि पञ्चमः सर्गः।